मान्यः नमो नमः सुप्रभातम् मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणैर्मुनिर्महर्षिभिरः दिवम् योऽष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्या सम्प्रदायकृतृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र ऊनत्रिंशः पाठः गतपाठः प्रवृत्तः। तत्र वयं नाडीमुष्ट्योश्च इति सूत्रम् आदौ पठितवन्तः। नाडीमुष्ट्योः उपपदयोः कर्मणोः ध्माधेटोः खश स्यात् इति स्य अर्थः दृष्टः। यथा संख्यं नेष्यते इति तत्र वार्तिकमपि पठितम्। नाम यथा संख्यमनुदेशः समानम् इति व्यवस्था अत्र न इष्यते, नापेक्षिता। ततः नाडिन्धमः, नाडिन्धयः, मुष्टिन्धमः, मुष्टिन्धयः एते प्रयोगाः साधिताः। ततः वार्तिकम् एकं पठितं घटिखारी खरीषूपसङ्ख्यानम् इति। तस्य घटिन्धमः, घटिन्धयः इत्यादि निरूपणानि साधितानि। ततः उक्तं खारी परिमाणविशेषः खरी गर्दभी गर्दभी तत्र खारिन्धमः खरिन्धमः खारिन्धयः खरिन्धयः इत्यादीनि रूपाणि साधितानि। एतावान् विषयः गते पाठे पठितः। श्रूयते खलु लक्ष्मणन् महोदय? आम् आचार्य, सम्यक् श्रूयते। प्रणमामि आचार्य। नमो धन्यवादः। आम्, एषः ऊनचत्वारिंशः पाठः प्रवृत्तः। अधुना अस्माकं क्रमे चत्वारिंशः पाठः अस्य कृदन्तप्रकरणस्य पूर्वकृदन्तप्रकरणस्य आरब्धः भवति। तत्र अग्रिमं सूत्रं पठनीयं वर्तते। तद्भवति उदिकूले रुजिवहोः इति। उदिकूले रुजिवहोः अस्य सूत्रस्य पदच्छेदं पश्यामः। उदि सप्तमी विभक्तेः एकवचनान्तं भवति। कूले इत्यपि तथैव सप्तमी विभक्तेः एकवचनान्तं। रुजिवहोः, रुजिवहोः इत्यत्र षष्ठी विभक्तिः भवति, परन्तु एषा षष्ठी पञ्चम्यर्थे भवति। सम्यक्, नाम अस्ति तु एषा विभक्तिः षष्ठी, परन्तु अस्याः षष्ठ्याः विभक्तेः अर्थः पञ्चमी एव भवति। पञ्चम्यर्थः यः सः एव भवति इति भावः। अतः तत्र अ, किं किम् अनुवर्तते इत्यपि द्रष्टव्यं। धातोः प्रत्ययः परश्च एते अधिकाराः यथावत् अत्र सम्बद्धाः भवन्ति। खशः एव प्रसङ्गः वर्तते। एजेः खश् इत्यतः खश् इत्यनुवर्तते।
सुपिस्थः इत्यतः सुपि इत्यनुवर्तते, कर्मण्यण् इत्यतः कर्मणि इति च अनुवर्तते। अतः सूत्रार्थं पश्यामः। उत्पूर्वाभ्यां रुजिवहिभ्यां, सम्यक्, एताभ्यां धातुभ्यां कूले कर्मण्युपपदे, नाम उपपदम् अत्र किमपेक्षितं, कूलम् इति। धातुः अपेक्षितः उत् उपसर्गपूर्वकः, उद् इति उपसर्गपूर्वकः रुज् धातुः अथवा वः धातुः भवेत्। उपपदं तु कर्मरूपं, तत्र अ, अपेक्षितं कूलं, कूल इति उपपदं कर्मरूपम् अपेक्षितं। तादृशे उपपदे खश् इति प्रत्ययः भवति इति सूत्रस्य अर्थः भवति। ततः रुजो भङ्गे इति धातुः अस्ति। कुत्र रुज् इत्यत्र, वः इत्यत्र प्रापणार्थकः धातुः भवति। वः प्रापणे, रुजो भङ्गार्थकः अस्ति इति स्मरामि, एकक्षणम्। अन्येऽपि सन्ति वा इति एकवारं पश्यामि। रुज् रोगार्थकः अपि अस्ति खलु। हा, गतिरेषणयो न न, भङ्गे हिंसायाम्, अस्तु अस्तु। हा, अनेकार्थत्वात् रोगार्थेऽपि अस्ति, भङ्गार्थकः अत्र वर्तते। हम्म, तदेव अत्र एतदर्थं बुद्धौ स्थापयन्तु। टु बेण्ड्, टु ब्रेक्, एषः अर्थः अत्र स्वीकरणीयः, यत् उदाहरणं वयं साधयन्तः स्मः। अत्र पश्यन्तु, कूलम् उद्रुजति इति, कूलमुद्रुजः, कूलमुद्रुजः इति एकम् उदाहरणम् अत्र साधने। विग्रहः कृतः एव, कूलम् उद्रुजति इति। ततः अत्र कूल इति कर्मणि उपपदे सति, नाम अम् एतस्य सुबोधातुप्रातिपदिकेन लुक् भवति। कूल अम् रुज इति अवस्थायां तत्र उदिकूले रुजिवहोः इत्यनेन खश् प्रत्ययः भवति। एषः किङ्गणीयः धातुः अस्ति, तुदादिगणीयः। आम्, अतः एव खलु गुणः अवरुद्धः भवति। सम्यक् पश्यन्तु, कूल उद् रुज् खश्, खशः अवशिष्यते। पुनश्चित् अस्ति खश्, अतः तुदादिभ्यः शः इत्यनेन श इति विकरणप्रत्ययः भवति। कूल उद् रुज् श, अर्थात् विकरणप्रत्ययः तस्य अ अवशिष्यते। अ अर्थात् खशः अ अवशिष्यते। का स्थितिः जाता, कूल उद् रुज् अ अ, द्वयोः अकारयोः अतो गुण इत्यनेन पररूपम्। कूल उद् रुजा, हा, तदेव गुणः तु न भवति। किमर्थं, सार्वधातुकमपित्, अपित् सार्वधातुकं ङितवत् स्यात्, सः श इति प्रत्ययः ङितवत् भवति। अतः कारणात् तत्र लघुपधः गुणः यः अस्ति तस्य ङिति च इत्यनेन निषेधः भवति। पुगन्तलघुपधस्य च इत्यनेन प्राप्यमाणः यः गुणः ङिति च इत्यनेन निषिध्यते। अतः उद्रोजः इति न भवति, उद्रुजः इत्येव भवति। कूल उद्रुज इति स्थिते उद्रुज अस्ति खिदन्तम्, अतः कारणात् अरुर्द्विषदजन्तस्य मुम् इत्यनेन सूत्रेण तत्र मुमागमः भवति। कूल म उद्रुजः, कूलमुद्रुजः, एवं रूपं सिद्धं भवति। एतत्तु कूल इति उपपदे उदुपसर्गपूर्वकात् रुज् धातोः खश् प्रत्ययस्य उदाहरणं दृष्टम्। इदानीं रुज् उदुपूर्वकात् उत्पूर्वकात् वः धातोः उदाहरणं कूलमुद्वः। अस्तु, ततः पूर्वं कूलमुद्रुजः एतस्य कः अर्थः, कूलम् आम् आम् उद्रुजति,
इत्यनेन किमपि उक्तं वा महोदय? तदेव प्रष्टव्यमिति हा मनसि आसीत् अस्ति। कूलम् उद्रुजः इति एतेन तत्र किं ग्राह्यम् इति चेत् अ, कूलम् उद्रुजति, हा, हा, तत्र कूलशब्दस्य अर्थः भवति एतद् यथा काचित् नदी भवति, चिन्तयन्तु एषा नदी अस्ति। अत्र कश्चन ग्रामः अस्ति, तस्मिन् ग्रामे एतानि कृषिक्षेत्राणि सन्ति। तर्हि अस्याः नदीतः एकः कृत्रिमः जलमार्गः निर्मीयते तं ग्रामं प्रति जलम् आनेतुम्। सः जलमार्गविशेषः पाइपलाइन द्वारा वा अथवा पुराकाले पाषाणैः वा एकम् एकं नाम तत्र आकृतिविशेषः निर्मीयते स्म। पश्चात् तत् पूराकाले तु सिमेण्ट् इत्यादि नापि न, परन्तु सामान्यतया मृत्तिकया एव निर्मीयते स्म। तत्र जलस्य प्रवाहः भवति स्म, जलं ग्रामं प्राप्नोति स्म। अतः ग्रामे क्षेत्रेषु तत्र जलेन सेचनं क्रियते स्म। अतः तादृशः निर्मितः कृत्रिमः मार्गविशेषः यस्मात् अथवा नलिकाविशेषः यस्मात् जलं गच्छति तत् कूलमित्युच्यते। अतः हम्म, हा, तादृशः कश्चन तटविशेषः यः कूलस्य भञ्जनम् अथवा भङ्गं करोति। अर्थात् इदानीं चिन्तयन्तु, नद्याः सकाशात् जलमार्गः नीयते। तर्हि नदी तु साक्षात् सर्वत्र नदी तु न भवति खलु, नद्याः तटभागः अपि भवति। चिन्तयन्तु, एषः तटभागः अस्ति, सम्यक् मध्ये नदी प्रवहन्ती वर्तते। अतः एषः यः तटभागः, सः यदा एतस्य कूलस्य भङ्गं करोति, तत्र अधिकवृष्टिकारणात् वा अथवा नद्याः एव अधिकप्रवाहकारणात्, अस्माभिः तटात् भूमेः खननं कृत्वा कूलं तु निर्मितं, परन्तु नद्याः अधिकप्रवाहकारणात् वा अथवा तस्य तटस्य तथा तत्र दार्ढ्यं नास्ति, तत् तटः भग्नः भवति। तटदेशस्य भङ्गकारणात् नाम नाशकारणात् सः तत् कूलं नष्टं भवति। अतः सः तटः उद्रुजः कूलमुद्रुजः तटः भवति इति अत्र अर्थः अवगन्तव्यः। अ, एतेन तु तथा उदाहरणविषये किमपि न उक्तं, नाम अर्थविषये कूलमुद्रुजः इति। तत्र अथवा यः कोऽपि केवलः तटः एव भवितुमर्हति इति नास्ति, पाषाणः अपि कूलमुद्रुजः भवितुमर्हति। चिन्तयन्तु, एतत् कूलम् अस्ति, पर्वतदेशे अस्ति एतत् कूलम् इति चिन्तयन्तु। तर्हि पर्वते तु उपरि एवं तत्र बृहत् बृहत् पर्वताः स्युः, एवं रीत्या पर्वतात् कश्चन पाषाणः पतितः पतितः आगत्य कूले पतितः चेत् तेन कूलस्य भङ्गः कृतः, नाशः कृतः, जलमग्रे न गच्छति। अतः सः पाषाणः अपि कूलमुद्रुजः भवितुमर्हति। कश्चन कृषकः एव मध्ये गत्वा तत्र एतं ग्रामं प्रति जलं गच्छति स्म, परन्तु सः स्वकीयं ग्रामम् अथवा स्वक्षेत्राणि अन्यत्र वर्तन्ते अन्यस्मिन् ग्रामे, तत्र जलं नेतुम् इच्छति। अतः अत्र आगत्य कूलस्य भङ्गं करोति, पिधानं करोति, कृत्वा तत् कूलम् अन्यत्र नयति। अतः
सः कृषकः अपि कूलमुद्रुजः भवितुमर्हति। कश्चन वृषभः आगत्य शृङ्गेण तत्र सम्यक्तया कुस्ती मल्लयुद्धमिव करोति। भवन्ति खलु केचन वृषभानां शृङ्गे शृङ्गयोः कण्डूतिः यदा जायते तदा ते परस्परं युध्यन्ति। अथ कुत्रचित् भूमौ गत्वा शृङ्गेण पादेन वा खननं कुर्वन्ति। सः आगत्य कूलस्य भङ्गं करोति चेत् सः अपि कूलमुद्रुजः भवितुमर्हति। एवं रीत्या अस्य अर्थं मनसि निधाय बहवः कूलमुद्रुजाः भवितुम् अर्हन्ति। स्पष्टम्? आं महोदय, नमस्कारः। हा। कूलमुद्वः अत्र किमपि नास्ति। पूर्वं रुज् धातुः स्वीकृतः, अत्र वः धातुः स्वीकरणीयः। अन्या सर्वापि प्रक्रिया पूर्वदेव। वः धातोः खश्, तुदादिभ्यः शः, मुमागमः, तत्सर्वं कूलमुद्वः। तर्हि वः प्रापणे इति धातुः अस्ति। नाम कूलं यः प्रापयति। इदानीं कूल उद्वः अपि बहवः भवितुम् अर्हन्ति। अपि च कूलस्य प्रापणं नाम कोऽर्थः? नाम इदानीं कूलं एषः अपि लाक्षणिकः इव अर्थः। नाम कूलम् उत्थाप्य तु कोऽपि न नेतुं शक्नोति खलु। कूलं तु यथा अस्ति तथैव अस्ति, परन्तु यदा नदीतः तेन यदा केनापि कृषकादिना जलं त्यक्तं तदा मध्ये सः पश्यन् गच्छति। जलं पृष्ठे पृष्ठे आगच्छति, मन्दं मन्दं सः अग्रे पश्यन् गच्छति कुत्रचित्। मध्ये कूलं पिहितं तु नास्ति, तस्य पाषाणादिकं तु न पतितम् अस्ति, क्वचित् अवरोधः तु नास्ति खलु इति जलम् आनीय क्षेत्रेषु प्रापयति। अर्थात् सः तत्र भावः भवति, नाम कूलं प्रापयति। नाम वः प्रापण इति धातुतः एषः अर्थः अवगन्तव्यः। अथवा एवमपि भवितुमर्हति, कूलं नास्ति, तस्य निर्माणं कृत्वा नद्याः तटप्रदेशादारभ्य ग्रामस्य कृषिक्षेत्रं यावत् प्रापयति कूलम् इत्यपि अर्थः भवितुम् अर्हति। कूलमुद्वहः एतद् भवन्ति। यथा भवतां तत्र आन्ध्रेषु कृष्णानदी अस्ति खलु, ततः कृषिक्षेत्राणां सेचनाय बहवः तत्र मार्गाः निर्मिताः भवन्ति, ततः जलं गच्छति। अस्माकमत्र हिमाचले पञ्जाबं प्रति अथवा सर्वमपि नार्त् इण्डिया प्रति याभ्यः नदीभ्यः जलं गच्छति, ताः पञ्च अपि नद्यः हिमाचलात् एव प्रवहन्ति। पूर्वं पञ्जाबे एव आसीत् एतत्। अतः अधः गत्वा किं भवति नाम पर्वतेभ्यः ताः नद्यः यदा निर्गच्छन्ति तदा पञ्जाबक्षेत्रे गत्वापि तत्र बृहद् बृहद् कूलानि निर्मीयन्ते। तानि कूलानि तु बृहद् बृहद् भवन्ति, नाम लघु नदीवत् एव तानि कूलानि कृत्रिमाणि एव। सिमेण्ट् इत्यादि पाषाणैः निर्मीयन्ते, कृत्रिमाणि एव, परन्तु बृहद् बृहद् कूलानि निर्मीयन्ते पञ्जाब हरियाणा राजस्थान इत्यादिषु कृषिक्षेत्रस्य सेचनार्थम्। अस्तु, तर्हि एवम् अत्र अर्थः अवगन्तव्यः। स्पष्टम्? आम् आं महोदय। अग्रिमं सूत्रं पश्यामः। सूत्रं वर्तते वहाभ्रेलिहः इत्यस्ति। तत्र वहाभ्रे सप्तमी विभक्तेः एकवचनं भवति, लिहः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। वहश्च अभ्रश्च, अत्र पश्यतु, वहश्च अभ्रश्च, वहाभ्रं समाहारद्वन्द्वः वर्तते, तस्मिन् वहाभ्रे इतरेतरयोगद्वन्द्वः अपि भवितुमर्हति स्म। तथा चेत् वहाभ्राभ्यां लिहः इति सूत्रं वक्तव्यं स्यात्, परन्तु लाघवेन समाहारद्वन्द्वमेव उक्तवान्। वहा क्षन्तव्य, वहाभ्राभ्याम् इति न, वहाभ्रयोः लिहः, यतः सप्तमी उपपदभूतौ एतौ स्तः शब्दौ, तदा नाम इतरेतरयोगद्वन्द्वः स्वीकृतः यदि स्यात् तर्हि तु वहश्च अभ्रश्च वहाभ्रौ तयोः वहाभ्रयोः इति वक्तव्यं स्यात्। परन्तु समाहारद्वन्द्वे तु एकवचनता एव भवति, नपुंसकलिङ्गता च एव भवति, अतः वहाभ्रे इत्युक्तम्।
लिहः इति पञ्चम्यन्तमुक्तमेव। धातोः प्रत्ययः परश्च एते अधिकाराः अत्र सम्बद्धाः भवन्ति। किञ्च एजेः खश् इत्यतः खश् अनुवर्तते कर्मणि इति कर्मण्यनित्यतः अनुवर्तते सुपिस्थः इत्यतः सुपि इति च अनुवर्तते। सूत्रस्य अर्थः अत्र न दत्तः अस्ति, सरलः एव अस्ति इति कारणतः अतः वयं स्वयं सूत्रार्थं कर्तुं शक्नुमः, अथवा व्याख्याता अपि तत्र तत्र सूत्रार्थं करोति यत्र यत्र सः यत्र यत्र मूले सूत्रार्थः न कृतः भवति। अतः व्याख्यानं पश्यन्तु। वहे अभ्रे च कर्मणि उपपदे, वहे अभ्रे च कर्मणि नाम वह इति उपपदं भवेत् अथवा अभ्र इति कर्म उपपदं भवेत् कर्मभूतं। तादृशे उपपदे सति लिहः, लिह आस्वादने इति धातुः भवति। तस्मात् धातोः खश् इति प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः भवति। इदानीम् उदाहरणं पश्यामः। तर्हि वः शब्दस्य अर्थं बोधयति आदौ। वहः वहति इति वहः उत्थापयति अथवा प्रापयति इति। स्कन्धः, वहः कः भवति? स्कन्धः, शोल्डर् इति प्रायः आङ्ग्लभाषायां वदन्ति वा, प्रायः हिंदी में बोलते हैं कंधा। तर्हि वहः कः भवति? स्कन्धः। तं लेढि, लेढि नाम लिह आस्वादने, लिह आस्वादने इति धातोः लट् लकारस्य प्रथमपुरुषस्य एकवचने लेढि इति रूपं भवति। लेढि लीढः लिहन्ति एवं रूपाणि भवन्ति। तर्हि यः वह वहं लेढि सः वहन् लिहः भवति। तर्हि अत्र वः उपपदे सति लिह धातोः खश् प्रत्ययः भवति। अयं धातु अपि तत्र अदादिगणीयो वा किं गणीयो? क्षणमेकं। लिहः प्रायः लेढि इति भवति खलु, तर्हि तु अदादिगणीयः एव स्यात् निश्चयेन। अदादिः उभयपदी सकर्मक, आम् आम् तत् सत्यं, परन्तु मम जिज्ञासा का, लिह तिप् अत्र तु लघुपदगुणः भवति लेढि इति। वहन् लिहः इत्यत्र लघुपदगुणः कुतः न जातः? वह लिह खश कर्तरिषप्, परन्तु तस्य अधिप्रभृतिभ्यः शपः इत्यनेन लुक्। तर्हि का स्थितिः अवशिष्टा? वह लिह सम्यक् सम्यक्। खश् शीत् अस्ति खलु, शीत्वात् सार्वधातुकमपि अस्ति। केन सूत्रेण? किमस्ति महोदय? वह उपपदे लिह धातोः खश् प्रत्ययः विहितः। सत्यं खश् शीत् अपि अस्ति, खित् अपि अस्ति, शीत् अपि अस्ति। सत्यं। शीत्वात् सार्वधातुकमपि भवति। केन सूत्रेण? तिङ्क्षित् सार्वधातुकम् किञ्चित् इत्यनेन। सार्वधातुकम् इत्यनेन शीत् अपि भवति। शीत् अस्ति, परन्तु ङित् अपि अस्ति। किमुक्तं हा, केन? गुणः न भवति न, तद् चित्वं। तद् तद् गुणः न भवति, तदर्थमस्ति ङित्त्वम् अपेक्षितं। ङित्त्वं केन? सार्वधातुक धातुकमपि सार्वधातुकमपि इत्यनेन। अपित् सार्वधातुकं ङित्वत् भवति। तर्हि खश् शीत् अस्ति, सार्वधातुकमपि अस्ति, परन्तु ङित् अस्ति सार्वधातुकमपि इत्यनेन अपित्वात्, पित् नास्ति, अतः कारणात्। अतः ङिद्वद्भावे लघुपदगुणस्य बाधः इति च इत्यनेन भवति। अतः लघुपदगुणः न भवति। अतः वह लिह वह लिहा। अरुर्दुषदजन्तस्य मुम् इत्यनेन मुमागमः भवति। मकारस्य अनुस्वारः वहं लिहा। कः? गौः। सम्यक्। अस्माकं तत्र वयं कस्यचित् गोः सविधे उपविशामः, गोः अथवा कस्याश्चित् गोः सविधे उपविशामः,
तर्हि गोः स्वभावः भवति अस्मान् लेढि, जिह्वया लेढि। मम तु गृहे गावः सन्ति, तत्र एका अस्ति लघ्वी वसुधा, एका अस्ति नंदिनी। तयोः सविधे यदा उपविशामि तदा सम्यक्तया केशेषु बालों में जो है कंघी कर देते हैं जीभ से, अर्थात केश, तदा तस्य कंक तस्य अपेक्षा एव न, कौङ् कौङ् द्वारा केशसन्निवेशः क्रियते खलु, कंक तस्य अपेक्षा एव न भवति। तदा गौः वदति अस्तु भवान् मया स्नपितः, नाम स्नानं कारितं, भवतः केशसन्निवेशः अपि कृतम्, अस्तु गच्छतु अधुना। अतः गावः स्मर्यन्ते, नाम उपविशामः नाम स्कन्दः तु एकमत्र उक्तं, परन्तु वः इति उपपदे सत्येव तत्र खश् भविष्यति। यदि तु शिरः लेढी तत्र तु खश् न भविष्यति। अतः स्कन्धादिकं लेढी जिह्वया तत् तस्य लेहनं करोति, तादृशः गौः वह्निलिहः गौः भवति। गौः एव भवेत् इति नास्ति, शुनकाः अपि केचन भवन्ति, बिडालः अपि केचन भवन्ति। अतः ये केऽपि वहस्य लेहनं कुर्वन्ति ते वह्निलिहाः भवितुम् अर्हन्ति इति भावः। ओह, अग्रे उक्तमेव खलु, यः विचारः अग्रे मया न पठितमेव। अदादित्वात् छपो लुक्, नाम अदादिगणे अस्ति लिह धातु, अतः शपः लुक् भवति, केन अधिप्रवृद्धिभ्यः शपः। खशः ङित्वान्न गुणः, अरे अरे एतत् मूले एव उक्तमस्ति। अस्तु, एतदहं पूर्वम् अवधानं न कृतवान्, अधुना कुर्वन्नस्मि। अस्तु, खशः ङित्वात् न गुणः, एतत् सर्वं विचारितं सम्यक्। तत्र किमस्ति अदादित्वात् शपः शपो लुक्। लुक्, ओ अस्तु अस्तु अस्तु, कषो नित्वात् खशः न ङित्वा गुणः, न गुणः, नित्वात् न गुणः। अस्तु महोदय। ङित्वञ्च कथं तद् विचारितमेव सार्वधातुकमपि तिष्ठेन। हा हा, सत्यं सत्यं। तत्र वहः वहः न, वहः इत्युक्ते स्कन्धः इति अर्थः अस्ति किल महोदय? आम् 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 स्कन्धं लेढि लेढि किल? आम्, स्कन्ध लेढि लीढः लिहन्ति एवम्। हा, लेढि इति प्रथमपुरुषे एकवचनं भवति किल, आम् लेढि। आम्, लट्लकार सत्यं। एव। सूत्रे द्वितीयम् उपपदम् उक्तम् अभ्रम् इति। तस्य विग्रहः तस्य उदाहरणं ददाति, अभ्रंलिहो वायुः। एषः लाक्षणिकः प्रयोगः। लाक्षणिकः लक्षणः अस्ति एव। अभ्रं भवति मेघः, अभ्रः भवति मेघः, तत् तं मेघं लेढि यः सः वायुः। इदानीम् अभ्रं तु आकाशे भवति, तस्य लेहनं नाम अत्र लेहनं स्पर्शार्थे अस्ति, आस्वादनार्थे नास्ति। यथा वायुः तु जडपदार्थः, वायुः कस्य पदार्थस्य कस्यचित् वस्तुनः कथम् आस्वादनं कर्तुं शक्नोति, न शक्नोति खलु। आस्वादानुभूतिः सजीवेषु एव भवन्ति, इन्द्रियवताम् एव भवन्ति। इन्द्रियमेव नास्ति वायोः, तर्हि कथं वा आस्वादनं स्यात्। हा, तर्हि अभ्रं लिहः वायुः नाम वायुः तत्र आकाशे विद्यमानस्य अभ्रस्य अर्थात् मेघस्य लेहनं करोति, अतः एषः वायुः अभ्रंलिहः भवति। अन्या सर्वापि प्रक्रिया पूर्वदेव। अतः एव यदा तस्य लेहनम् अर्थात् स्पर्शः, स्पर्शार्थे अत्र लिह धातु यदा स्वीक्रियते, तदा वायोः स्पर्शः मेघैः सह भवति, वायुः मेघान् इतस्ततः नयति। केरलात् तमिल्नाडुतः आन्ध्रदेशात् उत्थाप्य हिमाचलं प्रति आनयति। अतः अत्र वृष्टिः भवति, अन्यथा वृष्टिः एव न भवेत्। ततः अद्यत्वे मान्सून् तु आरब्धमस्ति इति चिन्तयामि। हा, यदा अहं केरळे भवामि स्म 4 वर्षाणि, तत्र तु मार्च् मध्ये वृष्टिः आरभ्यते स्म। अतः ततः मन्दं मन्दम् आगच्छन्ती स्यात् वृष्टिः। अतः सः अभ्रंलिहः वायुः ततः अभ्रान् अस्माकं देशं प्रति अपि
प्रेषयिष्यति। अद्यत्वे प्रेषितवान् अस्ति, अतः अद्यत्वे अत्र वृष्टिः जायमाना अस्ति प्रतिदिनं यत्र अहमस्मि। तत्परन्तु सः मान्सून् वृष्टिः न, सामान्या वृष्टिः, सामान्या वृष्टिः सा। एवम् अत्र उदाहरणम्। एषः शब्दः मेघदूते कालिदासेन प्रयुक्तः अस्ति महोदय। अभ्रंलिहः खलु। आम् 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 आम्, आम्, आम्। तेषामेव विवरणमस्ति। एवम् एवम् एवं मेघदूतम्। आम्, सम्यक् अस्ति। हम्म। एवम् अस्य सूत्रस्य विशेषः भवति। एकं सूत्रमस्ति अग्रिमं लघुसूत्रमस्ति, तदपि पठामः। परिमाणे पचः इत्यस्ति। परिमाणे सप्तमी विभक्तेः एकवचनान्तं भवति, पचः पञ्चम्यन्तं भवति। तदेव खश् अनुवर्तते, अधिकारत्रयमनुवर्तते, धातोः प्रत्ययः परश्च कर्मण्यण इत्यतः कर्मणि, सुपिस्तः इत्यतः सुपि। हम्म, ततः सूत्रस्य अर्थः अस्माभिः स्वयं द्रष्टव्यः। अत्र न कृतः वर्तते, सरलः अस्ति, तथापि व्याख्यातारं पश्यन्तु, अत्र पश्यन्तु। आदौ परिमाणं बोधयति। परिमाणं प्रस्थादि। प्रस्थादि मतलब कि पहले के समय में धान्य आदियों को मापने के लिए ऐसे एक बांस के अथवा लकड़ी के एक डोल टाइप अर्थात पात्र विशेषाः निर्मिताः भवन्ति स्म। कथम एवं एवं निर्मामि चेत् सम्यक् भवति। एवं पात्र विशेषाः। तदर्थं तत्र परिमाण वाचकाः ते शब्दाः अत्र ग्राह्याः। खारी परिमाणवाचकः शब्दः अस्ति, द्रोणः परिमाणवाचकः शब्दः अस्ति, तत्र प्रस्थः परिमाणवाचकः शब्दः भवति। एवं रीत्या अधुना तु अद्यत्वे तु परिवर्तितः सः कालः। अधुना तु परिमाणवाचकाः भिन्नाः भिन्नाः शब्दाः भवन्ति, किलो, ग्राम, टन्, क्विंटल। तस्मिन् कर्मण्युपपदे नाम परिमाणवाचकः यः शब्दः तस्मिन् स च कर्मभूतः भवेत्, तस्मिन् कर्मणि उपपदे पचेः खश् इत्यर्थः। पच धातोः खश् इति प्रत्ययः भवति इति। तर्हि तत्र उदाह्रियते प्रस्थं पचा स्थाली। स्थाली नाम एकः पात्रविशेषः यस्मिन् वयं पाकं कुर्मः अथवा यस्मिन् वयं खादामः। यस्यां खादामः सा स्थाली किञ्चित् लघ्वी भवति, यस्यां स्थाल्यां वयं पचामः सा स्थाली किञ्चित् पात्ररूपा भवति। उभयोः कृते स्थाली इति व्यवहारः अस्ति। प्रस्थं पच नाम प्रस्थपरिमिता, प्रस्थपरिमितं यत्किमपि धान्यमस्ति तत् पचति। का या स्थाली सा प्रस्थं पचा स्थाली भवति। तर्हि प्रस्थः अस्ति परिमाणवाचकः, यस्मिन् 5 केजि वा 10 केजि वा तद् द्रष्टव्यं। प्रस्थः नाम अद्यतनकाले कति किलो भवन्ति तत्र, तदनुसन्धानं करणीयम्। सपोज चिन्तयन्तु प्रस्थ 10 केजि आगच्छति एकस्मिन् प्रस्थे। प्रस्थ नाम परिमाणवाचकं पात्रं, परिमाणवाचकः पात्रविशेषः, उपकरणविशेषः। तर्हि प्रस्थपरिमितं तण्डुलं पचति या स्थाली, अथवा यत्किमपि धान्यं वा यत्किमपि, सा स्थाली प्रस्थं पच भवति। प्रस्थिति कर्मण्युपपदे पच धातोः खश् भवति, मुमागमः भवति, अन्यत् सर्वं भवन्तः जानन्ति एव। प्रस्थं पच इति यदा सिद्ध्यति ततः स्त्रीत्व विवक्षायां टाक् भवति, प्रस्थं पचा। अद्यत्वपरिवेशे यदि आधुनिकम् उदाहरणम् अत्र वदामि तर्हि चषकं पचा बाष्पस्थाली कोऽर्थः? चषकं पचं प्रेशर् कुकर् इत्यर्थः। नाम बाष्पस्थाली नाम प्रेशर् कुकर्। तादृशं प्रेशर् कुकर् यत् एकचषकपरिमितं तण्डुलं पक्तुं शक्नोति। यद्यपि
स्थाली न पचति, पचति तु कश्चन जनः एव तत्र स्थापयति, परन्तु तत्र विकृत्यादिकार्यस्य आश्रयभूता या वर्तते सा स्थाली भवति, पात्रं भवति। पात्रं विना कथं पाकः? अतः पाकक्रियायां स्थाल्याः अपि योगदानं भवति। अतः एषा स्थाली, अतः एतत् प्रेशर् कुकर् यदस्ति तत् चषकं पचः, चषकं पचं वर्तते यदि नपुंसकलिङ्गे प्रेशर् कुकर् स्वीकरणीयं। सम्यक्। एवं खारी इति परिमाणवाचकः शब्दः वर्तते, तत्र इतोपि अधिकं धान्यम् आगच्छति। खारी मध्ये चिन्तयन्तु 20 kg आगच्छति, तर्हि तस्य पाकाय तु एकं बृहत् पात्रम् अपेक्षितं, तच्च कटाहः। कदाचित् मन्दिरादिषु अन्यत्र अन्यत्र पाककरणं दृष्टं स्यात्, भवद्भिः बृहत् बृहत् पात्राणि भवन्ति। एवमेव कटाहः एकः भवति, एतादृशी किमपि तस्य आकृतिः भवति, एवं भवति, तत् एवं एवं किमपि रौण्ड् रौण्ड् भवति। पुनः एकं हेण्डल् अत्र भवति, एकम् अत्र भवति, सा कटाहः इत्युच्यते। तर्हि खारिपरिमितं धान्यं यस्मिन् पक्तुं शक्नुमः, तादृशः तत्र कटाहः, तादृशं पात्रं, क्षन्तव्यं, हा, तादृशः सः कटाहः खारिं पचः भवति। खारि इति दीर्घ ईकारान्तमस्ति, तदेव सर्वा प्रक्रिया भवति, खश् भवति, मुम् भवति, मुमि च खित्यनव्ययस्य, न, मुम् पश्चात् भवति, आदौ खित्यनव्ययस्य इत्यनेन खारी इत्यत्र दीर्घस्य ईकारस्य ह्रस्वः भवति, खारिं पचः कटाहः एषः अस्ति इति। सम्यक्। अथ आधुनिकानि अपि एतत् परिमाणवाचकः शब्दः तु कोऽपि भवितुमर्हति, चषकः अपि भवितुमर्हति। कंसः, कंसः अर्थात बॉल, कटोरी जिसे हिंदी में बोलते हैं, पात्र विशेषः। कंसं पचः, कंसं पचा स्थाली एवमपि कर्तुं शक्नुमः। तथा अत्र अवगन्तव्यम्। स्पष्टं मान्यः? दीर्घ इकारः कथं भवति महोदय? खारि तत्तु ण्यन्तः, स्त्रीलिङ्गप्रत्ययः, ङीप् ङीष् ङीप् किमपि ओ अस्तु। तथा अस्ति। तस्य ह्रस्वः भवति। स्पष्टम्? तत्र न खारी इति दीर्घ इकारः अस्ति किल, तत्र तु तस्य, खारी, हा, तथा खा खित्यनव्ययस्य इति सूत्रं पूर्वं पठितं, तेन ओ ह्रस्वः। एवम्, अस्तु अस्तु, हा, हा, ओके, पश्यामि तत्र। सत्यम्, अस्तु, पश्यामि महोदय। हा। सम्यक् स्पष्टं लक्ष्मणन् जी? प्रबला झांसी महोदये अवगम्यते? 40 कक्षा अस्ति न महोदय? एषा 40 कक्षा, आम् 40। 40 अस्तु। 40 पाठः, तो 40 कक्षा। अस्तु, तर्हि मङ्गलाचरणं कुर्मः। अग्रिमं सूत्रम् अग्रिमे पाठे पठिष्यामः, मितनखे चैत्यतः आरभ्य। कोऽपि प्रश्नः अस्ति यदि प्रष्टुं शक्यते। ॐ श्रौत्रार्हन्ति जणैर्मुम्नैर्महर्षिभिरहरदिवं तोष्टुयमानोऽप्यगुणो विभुर्ययतेतरान्। पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्या सम्प्रदायकृतुभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृतन्तप्रकरणस्यास्य तत्र आम् 40 एष पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयम् आदाय पुनः उपस्थिताः भवामः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।